नमः मित्राणि। तर्हि अद्य वयं स्मः एकस्मिन् पर्यटनस्थाने रामटेके स्थिता एकस्याम् अपूर्वाप्यां। तर्हि एषः अस्ति तत्र गमनस्य मार्गः। पश्यन्तु, मार्गः अपि कियान् सुन्दरः अस्ति। अत्र मार्गमुभयतः एवम् अनेके वृक्षाः सन्ति। अत्र पश्यतु, एकः वृक्षः वर्तते, अत्र फलानि अपि सन्ति। लीची सदृशम् एतत् फलं भवति। तर्हि एतत् फलं वयं खादितुमपि शक्नुमः। तर्हि अर्धः मार्गः अस्माभिः यापितः। अत्र पश्यन्तु, इदम् एकं पर्वतमस्ति। पश्यन्तु कियत् सुन्दरम् अस्ति इदं पर्वतस्य सौन्दर्यं पश्यन्तु। अत्र अधः एकः तडागः अपि वर्तते। तडागेऽस्मिन् एवं वृक्षाः अपि सन्ति। इतोपि इतः पश्यामश्चेत् इदम् अस्ति रामटेकगडमन्दिरं, यत्र प्रभुरामस्य निवासः जातः आसीत्। वापि इत्यत्र आगच्छन्तु, पश्यामः। वाप्याः समीपे एव अत्र आञ्जनेयस्य एकः विग्रहः वर्तते।